श्रीमन्नारायणीयम् अतः चतुर्दस्कन्दः अष्टादश दशकम् ऋतुचक्रवर्तिचरितम् जातस्य ध्रुवकुल एव तुङ्गगीते अङ्गस्य व्यजने सुतस यत् दोषव्यदितमतिसराजवर्य त्वत्पादे विहितमनावनम् गतो भूत् पापोऽक्षिपितलपालनाय वेनः पाराद्यैर् उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव शम् भूचक्रे तव यजनान्यसीत् सम्प्राप्ते हितकथनायतापसौघे मत्तोन्यो भुवनपति न कर्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेन तन्नाश खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यग्यतागे परिमदिता तदोर्दण्ड दोर्दण्डे दोर परिमतिते त्वमाविरासी श्रीकृष्णशरणं मम सर्वत्र गोविन्द गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द विख्यातः पृथुरिति तापसोपदिष्टैः सूतात्यैः परिणुतभावि भूरि वीर्यः कबलितसम्पदम् धरित्री आक्रान्ताम् निजदनुषासामामकाशी भूयस्ताम् भूयस्तां निजकुलमुख्यवसयुक्तै देवाद्यै समुचितचारुभाजनेषु अन्नादीन् अभिलषितानि यानि तानि स्वच्छन्दं सुरभितनुमदुदुहस्त्वम् आत्मानं यजति मकैस्वैत्रिदामन् आरब्धे शततमवाजिमेधयागे स्पर्तालुशतमकयेत्य नीचवेशो। हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वनौ तं मुनिवरमण्डले जूषो वृन्दानि कमलभवे क्रतो समाप्तौ साक्षात् मधुरिपु मधुरिभुमैक्षदा स्वयं स्वं तत्तत्तं वरमुपलभ्यभक्तिमेकाम् गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिवहं निशन् ऐचिष्टा सनकमुखान् मुनीन् पुरस्ता विज्ञानं शनकमुखोरितं ददान स्वात्मानं स्वयमगमो वनात् सेवी ततादृक् पृथुवपुरीशा सत्वरं मे मृगौघं प्रशमय वातगेह वासिं श्रीकृष्णशरणं